राम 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 सर्वेभ्यः श्री गुरुभ्यो नमः। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। We'll start the revision from 81st shloka. Who wants to tell? You can please raise your hands. Okay. Jayanti Nagarajan, you can tell the 81st shloka, ma. राम राम नमस्ते बंधु। नमस्ते ma. चल. समस्तै संसेव्यः सततमपि कामाक्षिविबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्ची कलरवैः भवत्या भिन्दानः भवगिरिकुलं जृम्भिततमो बलद्रोही मातः च तो विजयते। Anuradha Kannan, next 82nd shloka. Ram Ram Ram. Ram Ram. Chal. Same 81st man. Next 82nd. Okay. Vasantam bhaktanam api manasi nityam parilasad ghanachaya purnam suchimapi nirnantapasamanam. Ma'am, it has moved to 83. Nakhendu jyotsnabhihi shishiramapi padmodayakaram namamah kamakshyaha charanamαδhikascharya-karanam. Good. Shanti. Next Ram Ram. shloka. 3. Ram Ram, Kekarda. Ram Ram, Mami. Ram. Kavindranam nanam paniti guna citrikrtavachakam prapancha vyapara pragadana kalaushalinikim atak kurvan anabjam shagana pragmukyarmuni janaigim namasya kamasyaha Sharana Parameshti Vijayate. Ram Ram. In between, you should not stop. Wherever we like, okay? Actually, first line, Nana Bhaniti Gunachitri Kritavachaha. You have to continuously tell that word, okay? Few mistakes you did. So the same shloka will be repeated by Saraswati Balachandra. Third. Ram Ram Mami. Ram Ram. Chalo. कवीन्द्राणां नानाभणितगुणचित्रीकृतवचः प्रपञ्चव्यापारप्रकटनक I'm not able to hear you. मुनिजनैः I'm not able to hear you. அவன் கேட்கலையா? கொஞ்சம் கேட்காம இருந்தது. இப்ப சொல்லுங்க. Third line. अध कुर्वन्नब्जं सनकभृगमुख्यैर्मुनिजनैः नमस्य कामाक्ष्याः चरणपरमेष्टि विजयते. Okay, good. 84th shloka, Pushpa. Pushpa. Because I didn't get the connection. Namaste, namaste, thank you. 84, I have 84. Namaste. Bhavatyah kamakshi स्फुरितपदपङ्केरुहा भुवां परागाणां पुरैः
परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते 85th shloka. Kamala Shankar. राम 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 भगिनी Ram, solluங்க. तव स्त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं समलममुमेवाश्रितमभूत् जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः Okay, good. Maithili Gauri Shankar. Next shloka, 86. गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कर्ज्योदिषति ममता बन्धतमसः यतन्ते कामाक्षि प्रदिदिव त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः. Okay. Next. Usha Shankara Subramaniam. राम राम Ram, sollu. जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्तक्ष्मबृद्धमुगुमितसिन्धुप्रतिभटाः प्रसन्नाः कामाक्षी प्रसभमदरस्पन्दनकलाः भवन्ति समये त्वच्चरणयोः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः. Okay, the same shloka. Vasanta Rajan, can you repeat? Yes, ma. Ram Ram ma. Ram, sollu. जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्तक्ष्माभृन्दुमुगुमित सिन्धुप्रतिभटाः प्रसन्ना कामाक्षी प्रसभमदरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः. Okay, good. Kalpakam. जडानामभ्यं 88 ma. 88 okay 88 वहन्न shloka. yes राम राम वहन्नभ्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवातः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विधतदपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेव विदनुते. Okay. We'll move on to the new shloka now. 89th shloka. Sri Vidya, you can repeat now. Sri Vidya. Okay. It wasn't there. I think you have to promote Shweta, you have to promote Mahati, and I think Mahati has also joined. You have to promote her now. Yadatyantam
यदस्त्यन्तं यदत्यन्तं ताम्यति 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 अलसगति अस अलसगति अलसगति वार्तास्वपि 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 शिवे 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 यदत्यन्तम् रिपीट यदत्यन्तं यदत्यन्तं ताम्यत्यलसगति वार्तास्वपि शिवे ताम्यत्यगल ताम्यत्यलसगति वार्तास्वपि शिवे ताम्यत्यलसगति वार्तास्वपि शिवे तदेतत् कामाक्षि तदेतत् कामाक्षि तदेतत् कामाक्षि प्रकृति मृदुलम् मृदुलम् ते पदयुगम् ते पदयुगम् ते पदयुगम् प्रकृति मृदुलं ते पदयुगम् प्रकृति मृदुलं ते पदयुगम् प्रकृति मृदुलं ते पदयुगम् किरीटैः सङ्घट्टम् किरीटैः सङ्घट्टम् किरीटैः सङ्घट्टम् कथमिव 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 सुरौघस्य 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 सहते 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 किरीटैः सङ्घट्टम् कथमिव सुरौघस्य सहते किरीटैः सङ्घट्टम् कथमिव सुरौघस्य सहते किरीटैः सङ्घट्टम् कथमिव सुरौघस्य सहते मुनीन्द्राणाम् मुनीन्द्राणाम् आस्ते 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 मुनीन्द्राणामास्ते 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 मनसि च मनसि च मनसि च कथम् कथं कथं सूचिनिशिते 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 मनसि सूचिनिशिते मनसि च कथं सूचिनिशिते मनसि च कथं सूचिनिशिते Okay. मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते Okay, good. Next, Mahati, you can repeat 2 lines combined. I will tell, you can repeat it. Okay? यदत्यन्तं तां यत्यलसगति वार्तास्वपि शिवे तदेतत् कामाक्षि
प्रकृतिमृदुलन्ते पदयुगम् यदत्यन्तं ताम्यत्यलसगतिवार्तास्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलन्ते पदयुगम् यदत्यन्तं ताम्यत्यलसगतिवार्तास्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलन्ते पदयुगम् किरीटैः सङ्घट्टम् कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते Repeat the recite full shloka. यदत्यन्तं ताम्यत्यलसगतिवार्तास्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलन्ते पदयुगम् Kamakshi, you should not elongate the last Hraswa letter. Okay? Repeat. तदेतत्कामाक्षि प्रकृतिमृदुलन्ते पदयुगम् किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते Okay, good. Samhita, you can repeat the same shloka, ma. Full shloka. यदत्यन्तं ताम्यत्यलसगतिवार्तास्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलन्ते पदयुगम् किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते 1 minute. Just wait. I am adjusting my audios here. Just hold on. Samhita, you can repeat the shloka. Just a minute. Wait. No? Okay. Next shloka, ma. 90th shloka. Shweta. Just a minute. Let's remove. मनोरंगे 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 मत्के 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 मनोरंगे मत्के मनोरंगे मत्के मनोरंगे मत्के विबुध जन विबुध जन विबुध जन सम्मोद जननी सम्मोद जननी सम्मोद जननी विबुध जन सम्मोद जननी विबुध जन सम्मोद जननी विबुध जन सम्मोद जननी
सराग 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 व्यासंगम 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 सराग व्यासंगम सराग व्यासंगम सराग व्यासंगम सरस मृदु सरस मृदु सरस मृदु संचार सुभगा संचार सुभगा संचार सुभगा सरस मृदु संचार सुभगा सरस मृदु संचार सुभगा सरस मृदु संचार सुभगा मनोज्ञा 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 कामाक्षी कामाक्षि कामाक्षि मनोज्ञा कामाक्षी मनोज्ञा कामाक्षि मनोज्ञा कामाक्षि प्रकटयतु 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 लास्य प्रकरणम् लास्य प्रकरणं लास्य प्रकरणं प्रकटयतु लास्य प्रकरणम् प्रकटयतु लास्य प्रकरणं प्रकटयतु लास्य प्रकरणं रणन्मञ्जीराते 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 चरणयुगली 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 नर्तकवधूः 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 चरणयुगली नर्तकवधूः चरणयुगली नर्तकवधूः चरणयुगली नर्तकवधूः रणन्मञ्जीराते चरणयुगली नर्तकवधूः रणन्मञ्जी चरणयुगली नर्तकवधूः रणन्मञ्जीराते चरणयुगली नर्तकवधूः Okay, good. Now, Soumya, you can recite 2 lines. Okay. मनोरंगे मत्के विबुध जन सम्मोद जननी सरागव्यासंगम सरस मृदु संचार सुभगा मनोरंगे मत्के विबुध जन सम्मोद जननी सरागव्यासंगम सरस मृदु संचार सुभगा मनोरंगे मत्के विबुध जन सम्मोद जननी सरागव्यासंगम सरस मृदु संचार सुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्य प्रकरणम् रणन्मञ्जीराते चरणयुगली नर्तकवधूः मनोज्ञा कामाक्षि प्रकटयतु लास्य प्रकरणम् रणन्मञ्जीराते चरणयुगली नर्तकवधूः मनोज्ञा कामाक्षि प्रकटरणम्
रणन्मञ्जीराते चरणयुगलीनर्तकवधूः श्लोका recite full shloka. मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गम् सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्यप्रकरणम् रणन्मञ्जीराते चरणयुगलीनर्तकवधूः. Jayalakshmi, can you recite the same shloka? राम राम Ram Ram. मनोरंगे मत्के विबुध जन सम्मोद जननी सरागव्यासंगम सरसमृदु संचार सुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्य प्रकरणम् रणन्मञ्जीराते चरणयुगलीनर्तकवधूः. Okay, good. Next, Samhita. You can repeat the shloka, ma. Next shloka, 91. Parishpurvan Mataha Parishpurvan Mataha Pashupati Kapardam Charanarat Pashupati Kapardam Pashupati Kapardam Charanarat Paracham Hritpadmam Paracham Hritpadmam Paramabhanitinam Cha Mukutam Paramabhanitinam Cha Mukutam Bhavakye Pathodhau Bhavakye Pathodhau Pariharatu Kamakshi Mamata Paradhinatvam me
परिहरतु कामाक्षि ममतापराधीनत्वं मे परिहरतु कामाक्षि ममतापराधीनत्वं मे परिहरतु कामाक्षि ममतापराधीनत्वं मे परिमुषित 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 पाथोज महिमा पाथोज महिमा पाथोज महिमा. Okay, now Srividya, you can repeat 2 lines ma. परिष्कुर्वन्मातः पशुपतिकपर्दञ्चरणराट् पराचां हृत्पद्मम् परमभणितीनाञ्च मुकुटम् भवाख्ये repeat 2 times. परिष्कुर्वन्मातः पाशुपतिकपर्दञ्चरणराट् पराचां हृत्पद्मं परमभणितीनां च मुकुटम् परिष्कुर्वन्मातः पाशुपतिकपर्दञ्चरणराट् पराचां हृत्पद्मं परमभणितीनां च मुकुटम् भवाख्ये पाथोधौ परिहरतु कामाक्षि ममतापराधीनत्वं मे परिमुषितपाथोज महिमा भवाख्ये पाथोधौ परिहरतु कामाक्षि ममतापराधीनत्वं मे परिमुषितपाथोज महिमा भवाख्ये पाथोधौ परिहरतु कामाक्षि ममतापराधीनत्वं मे परिमुषितपाथोज महिमा. Okay, recite the full shloka ma. परिष्कुर्वन्मातः पशुपतिकपर्दञ्चरणराट् पराचां हृत्पद्मं परमभणितीनां च मुकुटम् भवाख्ये पाथोधौ परिहरतु कामाक्षि ममतापराधीनत्वं मे परिमुषितपाथोज महिमा. Okay, good. Mahati, you can recite the full shloka ma now. परिष्कुर्वन्मातः पशुपतिकपर्दञ्चरणराट् पराचां हृत्पद्मं परमभणितीनां च मुकुटम् भवाख्ये पाथोधौ परिहरतु कामाक्षि ममतापराधीनत्वं मे परिमुषितपाथोज महिमा. Okay, now you can repeat the next shloka. I think your camera is not working. Okay, no problem. Let us see. 92nd shloka. प्रसूनैः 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 सम्पर्कात् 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 अमरतरुणी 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 कुन्तलभवैः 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 अमरतरुणी कुन्तलभवैः अमरतरुणी कुन्तलभवैः अमरतरुणी कुन्तलभवैः प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः
प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानाम् अभीष्टानाम् दानात् दानात् अभीष्टानां दानात् अभीष्टानान् दानात् अनिशमपि अनिशमपि कामाक्षि कामाक्षि नमताम् नमताम् अनिशमपि कामाक्षि नमताम् अनिशमपि कामाक्षि नमताम् अनिशमपि कामाक्षि नमताम् स्वसङ्गात् स्वसङ्गात् कङ्केली कङ्केली प्रसवजनकत्वेन प्रसवजनकत्वेन च शिवे शिवे स्वसङ्गात् कङ्केली प्रसवजनकत्वेन च शिवे स्वसङ्गात् कङ्केली प्रसवजनकत्वेन च शिवे स्वसङ्गात् कङ्केली प्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्ताम् त्रिधा धत्ते वार्ताम् त्रिधा धत्ते वार्ताम् सुरभिरिति पादो गिरिसुते सुरभिरिति पादो गिरिसुते सुरभिरिति पादो गिरिसुते Okay, good. Soumya, you can repeat 2 lines now. प्रसूनैः संसर्ग wait 1 minute. प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमताम् प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमताम् प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमताम् स्वसङ्गात् कङ्केली प्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्ताम् सुरभिरिति पादो गिरिसुते
स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्ताम् सुरभिरिति पादो गिरिसुते स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्ताम् सुरभिरिति पादो गिरिसुते. Recite the full shloka, ma. प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानान् दानात् अनिशमपि कामाक्षि नमताम् स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्ताम् सुरभिरिति पादो गिरिसुते. Okay. Sri Vidya, you can recite full shloka, mana. Okay. प्रसूनै सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानान् दानात् अनिशमपि कामाक्षि नमताम् स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्ताम् सुरभिरिति पादो गिरिसुते. Okay, next shloka will continue because I want to finish in next 2 classes. 103 shlokas are there, so we'll take 6 shlokas today. Next class 5 shlokas. Next after that also 5 shlokas will be remaining. So I'll try to finish by 24th of this month. Okay, 93rd shloka. Vidya, you can repeat, ma. Okay. Mahamoha Tena Vyatikara Bhayat Palayati yaha Mahamohastena Vyatikara Bhayat Palayati yaha Mahamohastena Vyatikara Bhayat Palayati yaha Mahamohastena Vyatikara Bhayat Palayati yaha. Stena, you should not pull. Stena Vyatikara. Stena. Repeat this line once more. Okay. Mahamohastena Vyatikara Bhayat Palayati yaha Mahamohastena Vyatikara Bhayat Palayati yaha Vinikshiptam Swasmin Vinikshiptam Swasmin Nijajana Manoratnam Anisham Vinikshiptam Swasmin Nijajana Manoratnam Anisham
विनिक्षिप्तं स्वस्मिन् निज जन मनोरत्नमनिशं विनिक्षिप्तं स्वस्मिन् निज जन मनोरत्नमनिशम् सरागस्य सरागस्य उद्रेकात् सरागस्योद्रेकात् सततमपि कामाक्षि तरसा सततमपि कामाक्षि तरसा सरागस्योद्रेकात् सततमपि कामाक्षि तरसा सरागस्योद्रेकात् सततमपि कामाक्षि तरसा सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किमेवं पादोऽसौ किसलय रुचिं चोरयति ते किसलय रुचिं चोरयति ते Okay, we'll now 2 lines repetition. Vijayalakshmi Kirtivasan, can you do that, ma? महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशम् महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशम् महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशम् सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलय रुचिं चोरयति ते सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलय रुचिं चोरयति ते सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलय रुचिं चोरयति ते महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन्
निजजनमनोरत्नमनिशम् सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलय रुचिं चोरयति ते. Soumya, now you can recite the full shloka. After that, 2 shlokas by Sri Vidya, 2 shlokas by Mahati, 2 shlokas by Samhita. Whatever we have taught today. Okay? Soumya, recite this shloka now. महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशम् सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलय रुचिं चोरयति ते. How many shlokas we have taught today? Only 5 shlokas, huh? 88, 89? 89. 89 only Mama, started. 5, ma'am. 5 தான் இருக்கா? Okay, I thought 6. Okay, we'll finish off one more shloka also today, okay? 94th shloka. Sri Vidya, you can repeat, ma, now. Okay. Sada Swadunkaram Sada Swadunkaram Vishayalahari Shalikanikam Vishayalahari Shalikanikam Vishayalahari Shalikanikam Samaswadya Shrantam Samaswadya Shrantam Hridaya Shukapotam Janani me Hridaya Shukapotam Janani me Samaswadya Shrantam Hridaya Shukapotam Janani me Kripajale Phalekshana Mahishi Phalekshana Mahishi Kamakshi
रभसात् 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 कृपाजाले फाले क्षणमहिषि कामाक्षि रभसात् कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा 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 रुन्धिथाः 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 तव पदयुगी तव पदयुगी तव पदयुगी पञ्जरपुटे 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 तव पदयुगी पञ्जरपुटे तव पदयुगी पञ्जरपुटे तव पदयुगी पञ्जरपुटे. Okay, 2 lines repetition. Mahati, you can do now. सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयशुकपोतं जननित्मे सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयशुकपोतं जननि मे सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धिथाः तव पदयुगी पञ्जरपुटे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धिथाः तव पदयुगी पञ्जरपुटे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धिथाः तव पदयुगी पञ्जरपुटे. recite the shlokam. सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धिथाः तव पदयुगी पञ्जरपुटे. Samhita, same shloka, you can recite once. सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धिथाः तव पदयुगी पञ्जरपुटे. Okay. As I said before, Sri Vidya 89, 90, Mahati 91, 92, Samhita 93, 94. Instead of me, you three recite all the 6 shlokas, whatever has been taught today. Start. 89. Shweta, next slide you should do me. 89, 90, Sri Vidya. यदत्यन्तं तां यत्यलसगतिवर्त्मनि
वार्तास्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलन्ते पदयुगम् किरीटैः सङ्घट्टम् कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते Next. मनोरङ्गे मत्के विबुधजन सम्मोदजननी सरागव्यासङ्गम् सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्यप्रकरणम् रणन्मञ्जीराते चरणयुगली नर्तकवधूः Next. परिष्कुर्वन् मातः पशुपतिकपर्दं चरणराट् पराचं हृत्पद्मं पराचां हृत्पद्मं परमभणितीनां च मुकुटं भवाख्ये पाथोधौ परिहरतु कामाक्षि ममतापराधीनत्वं मे परिमुषितपाथोजमहिमा Next. प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमताम् स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्ताम् सुरभिरिति पादो गिरिसुते. Without mistake, you should try to tell. Okay. Samhita, tell. महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशम् सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वाधुङ्कारं विषयलहरीशालिकणिका समास्वाद्य श्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धीथाः तव पदयुगी पञ्जरपुटे. Okay, good. First line, Sada Swadunkaram, you should tell like that. Sada, you should not separate that. Okay, Sada Swadunkaram, like that you should tell. Sada Swadunkaram, you should not tell like that. Okay? Thanks. Okay, I just want to encourage the kids. All three are kids. Out of those three, Srividya is very small. I just wanted to encourage them. They are in their busy schedule of school education. They are coming coming as panelists. Okay? Okay, we'll finish off the class today. We'll meet next week. Buddhirbalam yashodhairyam nirbhayatvamarogata ajadyam vakpatutvancha hanumatsmaranad bhavet मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं
वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शरणं प्रपद्ये। जय सीताराम। राम राम राम। पुनर्मिलामः।